अखण्डमण्डलाकारम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो तस्मै श्रीगुरवे नमः। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयम् य एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतं शान्तम् व्योमातीतं निरञ्जनम् नादबिन्दुकलातीतम् तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं चैव तथा चैव चराचरम् व्याप्तं येन जगत्सर्वम् तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाताय तस्मै श्रीगुरवे नमः। अनेकजन्म सम्प्राप्त सर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेण तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वम् न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथो मद्गुरुस्त्रिजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदम् मन्त्रमूलं गुरोर्वाक्यम् मोक्षमूलं गुरोः कृपा। गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। सप्तसागरपर्यन्त तीर्थस्नानादिकं फलम् गुरोरङ्घ्रिपयो बिन्दु सहस्रांशेन दुर्लभम्। हरौ रुष्टे गुरुस्त्राता गुरोः रुष्टे न कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत्। गुरुरेव जगत्सर्वम् ब्रह्म विष्णु शिवात्मकम् गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुम्। ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयोऽसौ गुरुमार्गिभिः। यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेत् गुरुम्। गुरोः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवाः समर्थाः प्रभवादौ च कैवल्यं गुरुसेवया। गुकारस्त्वन्धकारश्च ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। गुकारः प्रथमो वर्णो मायादिगुणभासकः
ऋकारो द्वितीयो ब्रह्म माया भ्रांति विनाशकम् मंत्रराजमिदं देवी गुरुरित्यक्षरद्वयम् स्मृतिवेदार्थवाक्येन गुरुः साक्षात् परं पदम् श्रीमत्परब्रह्म गुरुं स्मरामि श्रीमत्परब्रह्म गुरुं वदामि श्रीमत्परब्रह्म गुरुं नमामि श्रीमत्परब्रह्म गुरुं भजामि संसारवृक्षमारूढाः पतन्तो नरकार्णवे येन चैवोद्धृताः सर्वे तस्मै श्रीगुरवे नमः। ब्रह्मानन्दम् परमसुखदम् केवलम् ज्ञानमूर्तिम् द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलम् अचलम् सर्वधी साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुम् तं नमामि। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव